व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसेवागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः यथा भवन्तः जानन्ति साम्प्रतं तृतीयाध्यायस्य तृतीयपादस्य व्याख्यानं प्रचलति। अद्य क्षिप्रवचने लृट् इति सूत्रस्य व्याख्यानं पूर्वं भविष्यति, अनन्तरं तत्र यानि सूत्राणि सन्ति तेषामपि व्याख्यानं भवति। अत्र आशंसायाम् इत्यस्य अनुवर्तनं भवति आशंसायां भूतवच्च इति सूत्रात्। तेन क्षिप्रवचने उपपदे आशंसायां गम्यमानायां धातोः लृट् लकारः भवति, लृट् प्रत्ययः भवति। भूतवच्च इत्यस्य अयम् अपवादः, अर्थात आशंसायां भूतवच्च इस सूत्र यद् भूतवच्च इति वर्तते, भूते यत् कार्यं भवति तस्य अवादत्वात् एतत् तत्सूत्रं प्रवाद्य या तत्कार्यं प्रवाद्य अनेन अत्र अयं तत्र लृट् प्रत्ययः विधीयते। उपाध्यायश्चेत् क्षिप्रम् आगमिष्यति, क्षिप्रं व्याकरणम् अध्येष्यामहे। अत्र भविष्यत् कालं तत्र कालः गम्यमानः वर्तते, अतएव आशंसायां गम्यमानम्। आशंसायां तत्र पूर्वसूत्रे भूतवत् कार्यं भवति, अत्र भविष्यत् कार्यं भवति। क्षिप्रवचन ग्रहणं पर्यायार्थम्। अत्र क्षिप्र इति शब्दस्य तत्र कथनं क्षिप्रवचनं, क्षिप्रः उच्यते अनेन इति क्षिप्रवचनम्, अर्थात् तत्पर्यायाणामपि ग्रहणं भवति। न क्षिप्रं शीघ्रम् आशु त्वरितम् एवं रूपेण एतेषामपि प्रयोगः भवितुमर्हति। यथा पूर्वप्रयोगे तत्र क्षिप्रं व्याकरणम् अध्येष्यामहे, उपाध्यायस्य क्षिप्रम् आगमिष्यति एवं रूपेण प्रयोगः वर्तते। क्षिप्रम् इति पदस्य स्थाने शीघ्रम् इति पदम्, आशु इति पदम्, त्वरितम् इति पदमपि दातुं शक्यते। न इति वक्तव्ये लृट् ग्रहणं लुटोपि विषये यथा स्यात्। अत्र न इति लिखितं न वर्तते, अतः न इत्यस्य अभावात् अकथनात् अत्र लृट् ग्रहणं यत् कृतं वर्तते तद् लृट् ग्रहणं लुटः अपि विषये भवतु नाम, अर्थात् तत् लुट् लकारस्य विषयेपि लृट् लकारस्य प्रयोगः स्यात्। यदा श्वः क्षिप्रम् अध्येष्यामहे, अत्र अध्येतास्महे इति न भवति, अर्थात् लुट् लकारस्य प्रयोगः न भवति, लृट् लकारस्य प्रयोगः भवति। एवं रूपेण काशिका ग्रन्थे एतस्य सूत्र विषये विचारः अत्र सञ्जातः। अधुना अत्र वयं विचारयामः भाष्ये कीदृशः विचारः एतत्सूत्रे वर्तते। एतस्मिन् सूत्रे क्षिप्रवचनं लृट् आशंसावचने लिट् विप्रतिषेधे। क्षिप्रवचने लृटः आशंसवचने अत्र नारायण क्षम्यताम्, क्षिप्रवचने लृट् आशंसावचने लिङ् प्रतिषेधे। क्षिप्रवचने लृट् आशंसावचने
लिंग भवति विप्रतिषेधेन, यतो आशंसायां लिंगपि भवति, अतः लिंगपि भवति विप्रतिषेधेन इति कथनं वर्तते। वार्तिकारस्य तस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। क्षिप्रवचने लिड् भवति इत्यस्य अवकाशः उपाध्यश्चेत् आगतः क्षिप्रम् अध्येष्यामहे। अशंसा वचने लिंग भवति इति अस्य अवकाशः वर्तते। उपाध्यायश्चेदागतः आशंसे युक्तो धीय इहोभयं प्राप्नोतु। उपाध्यश्चेदागतः आशंसे क्षिप्रम् अधीय लिंग भवति विप्रतिषेधेन एवं रूपेण विप्रतिषेधः अत्र साधितः। तात्पर्यम् इत्थं वर्तते, क्षिप्रवचने लिट् इति सूत्रम् उपादेश्चेत् आगतः क्षिप्रम् अध्येष्यामहे इत्यत्र चरितार्थम्। एवं आशंसावचने लिंग भवति इत्यस्य अवकाशः भवत्यश्चेत् आगतः आशंसे युक्तः अधीय इति। अत्र अयं प्रयोगः यः वर्तते, उपादेश्चेत् आगतः आशंसे क्षिप्रम् अधीय इति अत्र क्षिप्र शब्दस्य प्रयोगः वर्तते। अतः अत्र अन्यत्र लब्धावकाशयोः एकस्मिन् युगपत् प्रवृत्तिः तुल्यबलविरोधः तत्तुल्यबलविरोधः भवति। अत्र विप्रतिषेधेन अत्र लिङ् लकारः भवति। एवं रूपेण अत्र वार्तिककारः यत् कथितवान् तस्य समर्थनं व्याख्यानं च भगवान् भाष्यकारः कृतवान्। अग्रे तत्र वार्तिकं वर्तते, अनिष्पन्ने निष्पन्न शब्दः शिष्यो अनिष्पन्नत्वात्। अनिष्पन्ने निष्पन्न शब्दः शिष्यः शासितव्यः। अर्थात् अनिष्पन्ने यत्र निष्पन्न शब्दस्य प्रयोगः भवति तस्मिन् विषये शिष्यः शासितव्यः अर्थात् शिक्षणीयः। किं कारणम्? अनिष्पन्नता, तो सः शब्दः अनिष्पन्नः एव वर्तते। यथा देवश्चेत् भ्रष्टः निष्पन्नः शालयः। अत्र वृष्टिरेव न जातः तर्हि शालीनां निष्पन्नत्वमपि न स्यात्। अतः अत्र आशंसा वर्तते, तत्र भवितव्यं सम्पत्से शालयः इति। अत्र देवश्चेत् भ्रष्टः भवेत्, निष्पन्नः शालयः निष्पन्नः भवेयुः। एवमत्र आशंसा वर्तते, तत्र भवितव्यं सम्पत्स्यते शालयः। तत्र शालयः तत्र भवितव्यं सम्पत्स्यन्ते शालयः इति भवितव्यम् अस्ति। तात्पर्यं किं वर्तते, अर्थात् तस्मिन् विषये लिट् लकारस्य प्रयोगः भवतु, लुङ् लकारस्य प्रयोगः भवतु, लिट् लकारस्य वा प्रयोगः भवति, एतस्मिन् विषये विचार्य एव निर्णयः करणीयः इत्यस्य कथनम् एतस्य तात्पर्यं वर्तते। एतस्मिन् विषये कैयटः कथयति अनिष्पन्न इति अनाशंसार्थम् इदम्। यत्र आशंसा नास्ति तस्मिन् विषये अत्र अयं प्रयोगः भवति। भ्रष्टश्चेत् इत्यादि वस्तुस्वरूपकथनं वर्तते। अत्र नागेशभट्टः कथयति भविष्यति भूत प्रत्ययः वक्तव्यः इत्यर्थः। भविष्यत्काले भूत प्रत्ययः अत्र कथनीयः। अनाशंसार्थं आशंसयां पूर्वेण भूतवत् अतिदेशात् भवति। अर्थात आशंसयां भूतवच्च इति सूत्रे तत्र भूतवत् विषये तत्र भवति, तत्र तात् सिद्धः वर्तते, अत्र तथा नास्ति। अतः अत्र क्षिप्रवचने लिट् इत्यस्य प्रयोगः भवति इति तात्पर्यं सिद्ध्यते। अग्रे वार्तिकं वर्तते, सिद्धं तु भविष्यत् प्रतिषेधात्। अर्थात एतस्य कथनस्य आवश्यकता नास्ति। एतस्य लिट् आशंसायां लिङ् प्रतिषेधेन यत् कथनं वर्तते तस्य आवश्यकता नास्ति। तत् सिद्धं भवति। कथं? भविष्यत् प्रतिषेधात्। यतो भविष्यत् कथनं वर्तते तत्तु भूतवत् कार्यं भवति, अत्र भविष्यत् कार्यं भवति। यल्लोके भविष्यद्वाचिनः शब्दस्य प्रयोगं न मृष्यति, यतो हि लोकः वर्तते, यद् भविष्यद्वाचिनः शब्दस्य प्रयोगः भवति तस्य मर्षणं न कर्तुं शक्यते, न मृष्यति। अत्र प्रयोगः यथा कश्चिदाह देवश्चेत् वृष्टः सम्पत्स्यते, देवश्चेत् वृष्टः सम्पत्स्यन्ते शालयः चेत् एतस्मिन् काले शोभना वृष्टिः भवेत् तर्हि शालयः अवश्यमेव सम्पन्नाः भविष्यन्ति। एवं रूपेण तत्र प्रयोगः जायते।
देवश्चेत् दृष्टः सम्पत्स्यन्ते शालयः। अत्र अयमेव प्रयोगः भवति। स उच्यते मैवं वोचः सम्पन्नाः शालयः इत्येवं ब्रूहि, एवं प्रयोगः न भवति। एतस्य विषये तत्र नागेशभट्टः अत्र किञ्चित् तत्रैवेति इति प्रतीकमादाय कैयटस्य कथयति। अपशालि बीज संयोग रूप निष्पत्तौ एव अत्र प्रायः निष्पूर्वक पदेर वर्तमानत्वात् तद्वाचकत्वात् इत्यर्थः। अत्र अपशालि बीज संयोग रूप निष्पत्तौ एव, शालि बीजानां यदा शालि अप अर्थात जलम शालि बीज संयोग रूप निष्पत्तौ एवत्र प्रायः निष्पूर्वक पदेर वर्तमानात् तद्वाचकत्वात् इत्यर्थः इति तस्य तात्पर्य भवति। निष्पदेः इति उपलक्षणं संपदेरपि, संपद्यमानस्यापि उपलक्षणं निष्पदि इति शब्दः वर्तते। अतएव निष्पत्ते रीति पाठे पि अयमेव अर्थः एतस्य संपद्यते। स्थिपा निर्देशात् यस्तु स्थिपा निर्देशस्तु कर्तृर्थकत्वाभावान् न कृतः। अत्र यतो स्थिपा निर्देशः वर्तते, यस्तु कर्तृर्थकत्वाभावात् अत्र कर्तृत्वं तस्य नास्ति, अतः अत्र नावत्। एवं सत्कार्यवादे तत्रैव निष्पत्तेः वर्तमान सत्कार्यवादे सिद्धान्ते सांख्य सिद्धान्तेपि निष्पत्तिरेव उच्यते। एवं रूपेण अत्र निष्पत्ति शब्दस्य प्रयोगः कृतः वर्तते इत्येवं व्याख्यानं कृतवान्। अग्रे तत्र वार्तिकं वर्तते हेतुभूत काल संप्रेक्षितत्वात् वा हेतुभूत काल संप्रेक्षितत्वात् पुनः सिद्धमेतत्। यतो हेतुभूत काल संप्रेक्षितं वर्तते। हेतुभूत कालं किमस्ति? वर्षं वर्तते। वर्षकाला च क्रिया, वर्षकाल तत्र क्रिया भवति। एतस्य व्याख्यानं वदति कैयटः। कारण संबंधः कालः कार्यस्य व्यवस्थाप्यते। तत्र कालः कारणेन संबद्धः वर्तते, तो कारण संबद्धः कालः कार्यस्य व्यवस्थाप्यते। कार्यस्य व्यवस्थापने तत्र तस्य स्थितिर् भवति। कारणान्तरापेक्षा भाव प्रतिपादनाय। किमर्थं? कारणान्तरापेक्षा भाव प्रतिपादक अर्थात कारणान्तरस्य तत्र अपेक्षा न भवति। हेतुभूतस्य वर्षार्धे यः कालः स एव कार्ये संप्रेक्षितः वर्तते, अर्थात तेनैव तत्र शालीनां सम्पादनं भवितुमर्हति। कारणस्यैव कार्यरूपतया वीक्षते, यो हि कारणमेव कार्यरूपेण फलति इति सांख्य सिद्धान्तः वर्तते। कारण कारणयोः अभेदाध्यवसायात्, यतो हि कार्य कारणयोः अभेद विवक्षा भवति। यथा तत्र घटं प्रति मृत् कारणं वर्तते, अनयोः तत्र अभेदः एव। अतएव मृत्तिकया घटस्य निष्पत्तिर्जायते। भाष्यकारस्त्वेतदेव च वस्त्वन्यथा व्याचष्टे हेतुभूत काल संप्रेक्षितत्वात् वा पुनः सिद्धमेतत् इत्येव रूपेण इति भाष्य पंक्तेः व्याख्यानं कैयटेन विहितम्। अत्र हेतुभूतस्य हेतुत्वं प्राप्तस्य मेघादेः यः कालः स विवक्षितः भवति। स एव वर्षस्य कालः वर्तते। वर्षस्य च यः कालः स एव निष्पत्ति क्रियायाः हेतुः भवति। यतो वर्षा एव न स्यात् तर्हि किं स्यात्? वर्षाकालः तत्र अपेक्षितः भवति। अग्रे तत्र भाष्य विचारः वर्तते। यदि तर्हि निष्पन्नो अर्थः किं निष्पन्न कार्याणि न क्रियन्ते। यदि तर्हि अर्थः निष्पन्नः सिद्धः, किं निष्पन्न कार्याणि न क्रियन्ते। निष्पन्न कार्याणि कथं न भवन्ति? प्रश्नः भवति कानि निष्पन्न कार्याणि?
उच्यते भोजनादि यतो शालीनां भक्तं ते दास्यामि एवं रूपेण तद तेषां तत्र भोजनादि कार्यं स्यात् तत्र शाल्यन्येन कथं तत्र निष्पन्न कार्याणि न भवन्ति। एतत् समाधानं भाष्यकारः कथयति अन्यत् इदानीम् एतत् उच्यते अर्थात भवतः कथनं तत्र भिन्नं वर्तते इत्यर्थः। कथं भिन्नं वर्तते किं निष्पन्न कार्याणि न क्रियन्ते इति यत् कथनं भवतः वर्तते तत्र उचितं नास्ति। यत्तु तन्निष्पन्नोऽर्थः न निष्पन्न इति यतः निष्पन्नो अर्थः अपि तद्रूपेण निष्पन्नः नास्ति। सनिष्पन्नो अर्थः अवश्यं खल्वपि कोष्ठगतेष्वपि शालिषु अवहानादीनि प्रतीक्षाणि यतो हि यथा धान्यादिकं वर्तते। तेन किं भवति तस्य कश्चन संस्कारः भवति। कः संस्कारः? तुष विमोक रूपः संस्कारः। तुष विमोकानन्तरमेव तानि शाल्यन्यानि तत्र तण्डुलानि भवन्ति। तेषामेव पाकादिकार्ये कृते सति भोजनादिकार्यं कर्तुं शक्यते। तत्र तुषसहितस्य शाल्यन्यस्य पाकः अधिकं न क्रियते। अतएव अत्र भाष्यकारः कथयति यत् तत्तन्निष्पन्नोऽर्थः स न निष्पन्नः स निष्पन्नोऽर्थः ग्राह्य अवश्यं खल्वपि कोष्ठगतेष्वपि शालिषु शाली अन्यस्य अन्नस्य तत्र कोष्ठगतेष्वपि अवहानादानि प्रतीक्षाणि अवहानादिकं प्रतीक्षते। एवं विहापि निष्पन्नः अर्थः अवश्यं तु जरणादीनि प्रतीक्षाणि। अब अत्र अर्थः निष्पन्नः प्रथमं यत् कार्यं तज्जातं द्वितीयं यत् कार्यं जरणादिकं तत् प्रतीक्षं वर्तते। तदनन्तरमेव तस्य अंकुरादीनि तेषां तत्र पक्वादिकं भवति। अग्रे तावत् एतस्मिन् विषये चिन्तयति भाष्यकारः अस्त्यर्थानां भवन्त्यर्थे सर्वा विभक्तयः कर्तुः विद्यमानत्वात्। अस्त्यर्थानां भवन्त्यर्थे सर्वाः विभक्तयः शासितव्याः। अस्त्यर्थानां धातूनां भवन्ति इत्यर्थे सर्वाः विभक्तयः शासितव्याः अर्थात् तस्मिन् अर्थे विधातव्याः इत्यर्थः। यथा कूपोऽस्ति कूपः भविष्यति कूपः भविता कूपः अभूत् कूप आसीत् कूपः बभूव। अर्थात तत्सर्वत्र तत्र यत्र यत्र असधातोः प्रयोगे अस्त्यर्थकानां धातूनां प्रयोगः यथा असधातुः ऋतुवर्तने धातुः एवमेव तत्र विद सत्तायाम् इति धातुः एते सर्वेपि धातवः भवन्त्यर्थे तत्र अपि भवन्ति। यथा कूपोऽस्ति इति कथने सति कूपः भविष्यति कूपः भविता कूपः अभूत् कूपः आसीत् कूपः बभूव कूपः एवमेव तत्र प्रयोगः एते भवन्ति। कथं पुनर्ज्ञायते भवन्त्या एषः अर्थः अर्थात एवं अर्थः तत्र भूधातोः एव कथं ज्ञायन्ते उच्यते कर्तुः विद्यमानत्वात्। कर्तुः अत्र विद्यमानः भवति कर्ता अत्र विद्यते। कथं पुनर्ज्ञायते कर्ता अत्र विद्यते इति प्रश्नः भवति। कूपः अनेन कदाचित् दृष्टः कूपः अनेन कदाचित् दृष्टः अर्थात कूपं सः कदाचित् दृष्टवान्। न चास्य कञ्चिदपि अपायं पश्यति तस्मिन् विषये तत्र कञ्चित् अपायं विघ्नादिकं न पश्यति। स तु तत्र बुद्ध्या नित्यां सत्ताम् अध्यवश्यति। बाधाभावात् तत्र बुद्ध्या नित्यां सत्ताम् अध्यवश्यति निश्चिनोति। अत्र कूपः अस्ति एवं रूपेण तस्य निश्चयात्मिका बुद्धिः जायते। तेन तथा तस्य भानं भवति ज्ञानं भवति। एतस्मिन् विषये समाधानं वदति भाष्यकारः वार्तिककारश्च
सिद्धम तु यथा स्वकालम समुच्चारण। सिद्धम एतत् कथम? यथा स्वकाल मेता विभक्तया, यथा स्वकालम एताः विभक्तया स्वेषु कालेषु प्रयुज्यन्ते। अर्थात एताः सर्वाः अपि विभक्तया यस्मिन् यस्मिन् काले निर्दिष्टाः सन्ति तस्मिन् तस्मिन् काले तेषां विधानं भवति। यथा स्वकालम एताः विभक्तया स्वेषु कालेषु प्रयुज्यन्ते। अत्र अवात्वत्तात् इति वार्तिकं वर्तते। यन्न भाष्यन्ते ता तथा न भाष्यन्ते न कथयन्ति इत्यर्थः। अग्रे तत्र वार्तिकं भवति असिद्ध विपर्यासश्च। असिद्धश्च विपर्यासः विपरीतः वर्तते। न हि इह कश्चित् कूपोऽस्ति इति प्रयोक्तव्ये कूपः अभूत् इति प्रयुङ्क्ते। अर्थात विपरीत कथनं न भवति। कूपोऽस्ति इति वर्तमान कालः, कूपः अभूत् इत्यत्र भविष्य तत्र भूतकालः। तो कूपोऽस्ति इति प्रयोक्तव्ये कूपः अभूत् इति प्रयोगः कदाचित् न भवति। किं पुनः कारणं? न वा भाष्यन्ते असिद्धश्च विपर्यास इति कथनस्य कः आशयः? यतो हि वार्तिकद्वयं पूर्वं प्रयुक्तं। तत्र प्रथमं तत्र कथनं वर्तते न वा भाष्यन्ते इति व्याख्यानं वर्तते अवात्वत्वात् इत्यस्य। एवञ्च तदनन्तरम् असिद्धश्च विपर्यासश्च असिद्ध विपर्यासश्च इति यत् वार्तिकं वर्तते अनयोः किं तात्पर्यम्? एतस्मिन् विषये अत्र भाष्यकारः समाददाति किं पुनः कारणो न वा भाष्यन्ते असिद्धस्य विपर्यासः। इह हि किञ्चित् इन्द्रिय कार्यं किञ्चित् बुद्धिकर्म। अत्र कारणमित्थं वर्तते किञ्चित् इन्द्रिय कर्म वर्तते। तत्कार्यम् इन्द्रियेण ज्ञायते। किञ्चित् बुद्धिकर्म भवति। तत्र किञ्चित् बुद्धिकर्म, बुद्धि कीदृशा भवति? निश्चयात्मिका बुद्धि। स बुद्धि तत्र निश्चिनोति तस्य विषये। अतएव अत्र उच्यते इंद्रिय कर्म समासाधनम। इंद्रिय कर्म समासाधनम तस्य तत्र तथा करणीयम्। बुद्धि कर्म व्यवसाय। इंद्रिय कर्म समासाधनम सम्यक आसाधनम लभनम प्राप्तित्यर्थ। बुद्धि कर्म व्यवसाय निश्चयात्मिक। बुद्धेः कर्म भवति निश्चय करणम निश्चितत्व विधानम्। एवं ही कश्चित् पाटलिपुत्रं जिगमशुः आह। कश्चन एवं भूता यः पाटलिपुत्रं गन्तुम् इच्छति स कथयति यः अयम् अध्वा गन्तव्यः पाटलिपुत्रात् पाटलिपुत्रात्। अयम् यः अध्वा मार्गः गन्तव्यः पाटलिपुत्रात् गन्तव्यः इति पक्ति। एतस्मिन् कूपः भविष्यति। अनद्यतने कूपः भविता एवं रूपेण वदति। समासाद्य कूपः अस्ति। समासाद्यतिक्रम कूपः अभूत्। यदा अत्र यस्य प्राप्तुं यजाति समासाद्य यदा अग्रे तो समासाद्य कूपः अस्ति इति वदति। समासाद्य अतिक्रम्य कूपः अभूत् इति वदति। तो समासाद्याय अतिक्रम इषित्वा प्राप्तमपि वान् तस्य अतिक्रमणमपि कृतवान् पुनः निवासमपि कृतवान्। अनन्तरं वदति कूपः आसीत् इति वदति। तो समासाद् अतिक्रम्य उषित्वा विस्मृत्य एवं भूताः एताः क्रिया यदा संजाताः तदा प्रयोगं कथं विदधाति स कूपः बभूव। तद यदेन्द्रिय कर्म तदेताः विभक्तया। यथा यथा इंद्रिय कर्म भवति तेन रूपेण तत्र व्यक्तीनां विधानमपि जायते तथा स्वरूप सिद्धिः अपि भवति तथा ते प्रयोगाः भवन्ति इत्यर्थः।
यदा हि बुद्धिकर्म तदा वर्तमाना भविष्यति। यदा बुद्धिकर्म भवति बुद्धि सदैव वर्तमाना भवति तर्हि सर्वत्र वर्तमान कालस्य प्रयोगः स्यात्, अन्यस्य प्रयोगः न स्यात्। एवं क्षेप्रवचने लिट् इति सूत्रस्य व्याख्यानं सम्यक्तया भगवता भाष्यकारेण विहितम्। अग्रे तत्र सूत्रं वर्तते नाद्यतनवत क्रिया प्रबन्ध सामीप्ययोः इति सूत्रं वर्तते। एतस्य विषयेपि काशिकाकारस्य शोभनं व्याख्यानं वर्तते। अत्र विषये कैयटः नारायण काशिकाकारः प्रतिपादयति यत् भूतान्यद्यतने भविष्यत् अन्यद्यतने च लंग लुटौ विहितौ। भूतान्यद्यतने लंग लकारस्य विधानं भवति, भविष्यत् अन्यद्यतने लुट् लकारस्य विधानं भवति। तयोः अयं प्रतिषेधः। उभयोः भविष्यदनद्यतनस्य भूतान्यद्यतनस्य च अत्र अयं शास्त्र विशेषः तस्य अपवादः भवति, प्रतिषेधकः भवति। अनद्यतनवद् प्रत्यय विधिर्न भवति क्रिया प्रबन्धे सामीप्ये च गम्यमाने। अद्यतनवत् प्रत्यय विधिर्न भवति क्रिया प्रबन्धे सामीप्ये च गम्यमाने इति सूत्रार्थः। नाद्यतनवत् क्रिया प्रबन्ध सामीप्ययोः इत्यस्य। कालानां सामीप्यं तुल्य जातीयेन अव्यवधानम्। कालानां सामीप्यं किं भवति? तुल्य जातीयेन समान जातीयेन अव्यवधानम्, क्वचित् व्यवधानं न स्यात्। यावज्जीवं भृशम् अन्नम् अदात्, भृशम् अन्नं दास्यति, यावज्जीवं पुत्रः अध्यापिपत्, यावज्जीवम् अध्यापयिष्यति। अत्र कस्यचित् मध्ये तत्र व्यवधानो न भवति। एवं रूपेण एतस्य विषये चर्चितं काशिकाकारेण। यतोहि अत्र क्रियाप्रबन्ध विषये एते विचारः सामीप्ये खल्वपि येन पौर्णमास्यतिक्रान्ता एतस्याम् उपाध्यायः अग्नीन् आधितो। या इयं पौर्णमास्यतिक्रान्ता, तो इयं पौर्णमास्या अविमासी अनेन अतिक्रान्ता व्यतीता इत्यर्थः। एतस्याम् एतस्य अयम् उपाध्यायः अग्नीन् आधीत। एतस्यां पौर्णमास्याम् उपाध्यायः अग्निन् आधीत। अग्ने विषये, अग्निमंत्र विषये तत्र आधान विषये तत्र विचारितवान्। सोमेन अयष्ट गाम अदित एतद् वाक्यं वर्तते। अत्र अग्रे तत्र या इयम् अभावस्यास्य गामनी आगामनी एतस्याम् उपाध्याय अग्निन् आधास्यते सोमेन यक्षते सगाम दास्यते। अत्र या इयम् अभावस्य आगामनी क्षमताम् यदा इयम् अमावस्या आगामनी, अमावस्या आगामनी अवश्य वर्तते, एतस्याम् अमावस्यायाम् उपाध्याय अग्निन् आधास्यते सोमेन यक्षते स गाम दास्यते। अत्र अमावस्यायाम् आगामनी या अमावस्या वर्तते इयम्, तो एषाम् अमावस्यायाम् उपाध्यायः अग्नीनां तत्र आधानं करिष्यति, सोमेन यागं करिष्यति, गवां दानं च करिष्यति इत्यर्थः। तो द्वौ प्रतिषेधौ यथा प्राप्तस्य अभ्यनुज्ञापनाय।
तो यथा प्राप्तस्य अभ्यनुज्ञापना यथा प्राप्तस्य तत्कार्यं भवतु अनयोः द्वौ प्रतिषेधौ येनयोः तत्र ज्ञापनाय अयं विचारः समागतः वर्तते। इत्थम् अत्र काशिकाकारः एतत् सूत्रस्य व्याख्यानं विदधाति। भाष्यकारः अपि एतस्य शोभनं व्याख्यानं वदति। पश्यामस्तावत् नाद्यतनवद् क्रियाप्रबन्ध सामीप्ययोः किमर्थम इमौ द्वौ प्रतिषेधौ उच्येते। अतः क्रियाप्रबन्ध सामीप्य विषय अद्यतनवत् कार्यं न हो अनद्यतनवत् कार्यं न भवति तस्य प्रतिषेधस्य का किं तात्पर्यं वर्तते। किमर्थम इमौ द्वौ प्रतिषेधौ उच्येते न अद्यतनवत् इत्येव उच्येत। केवलं सामान्येन सूत्रं स्यात् न अद्यतनवत् न अनद्यतनवत् इत्येव सूत्रं स्यात्। क्रियाप्रबन्ध सामीप्य इति कथनस्य किं तात्पर्यम् इत्यर्थः। एतस्य समाधानं वदति यत् न अद्यतनवत् प्रतिषेधो लुङ् लृटोः प्रतिषेधः अर्थात अनद्यतनवत् न अनद्यतनवत् प्रतिषेधः यत् अनद्यतनवत् प्रतिषेधः वर्तते सः लङ् लकारस्य लुट् लकारस्य प्रतिषेधः अस्ति इति न वक्तव्यम् इत्यर्थः। अनद्यतनवद् वचने हि विधानम् अद्यतनवद् वचने हि विधान अर्थात अद्यतनवद् वचने विधानं भवति अनद्यतनवत् कार्यं न भवति इत्यर्थः। अद्यतनवद् वचने हि सति विधानम् इदं विज्ञायेत अर्थात तस्मिन् विषये तस्य प्रयोगः भवति। अर्थात यथा यतोहि अनद्यतनवत् क्रियाप्रबन्ध सामीप्योः एतस्य विषये यत् उक्तवान् यत् क्रियाप्रबन्ध विषये सामीप्य विषये अनद्यतनवत् कार्यं न भवति। अनेन किम् आयातम् अनेन एतदेव आयातम् यत् अद्यतनवत् कार्यं भवति इत्यर्थः। अर्थात भूतानद्यतने भविष्यदनद्यतने च लङ् लुटौ विहितौ तयोरयम् अत्र प्रतिषेधः भवति अनेन सूत्रेण। तेन किम् आयातम् अद्यतनवद् वचने हि विधानम् इति आयाति। तत्र उच्यते तत्र लड् विधि प्रसंगः इत्थम् उच्यते तर्हि लट् लकारस्य विधानम् अत्र स्यात् तत् लड् विधि प्रसज्येत। उच्यते लुङ् लृटोश्च अयथाकालम् इति वार्तिकं वर्तते। एतस्य व्याख्यानं विदधाति वार्तिकस्य नागेशभट्टः नारायण भाष्यकारः लुङ् लृटोश्च अयथाकालं प्रयोगः प्रसज्येत। अयथाकालं नाम यस्मिन् काले अनयोः विधानं भवति तद्भिन्न काले कालमतिक्रम्य यथाकालं लुङ् लकारस्य तत्र सामान्य भूते प्रयोगः भवति एवं लृट् लकारस्य सामान्य भविष्यति प्रयोगः भवति। अनेन विधानेन किं स्यात् यत् सामान्य भविष्यति काले लृट् लकारस्य सामान्य भूतकाले लुङ् लकारस्य प्रयोगः सम्यक्तया स्यात्। लुङोऽपि विषये लृट् स्यात् किन्तु अत्र किं स्यात् लुङः विषये लृट् प्रयोगः स्यात्। लृटस्य विषये लुङ् यथा स्यात् एतदर्थम् एतत् उच्यते। अद्य पुनरयम् द्वौ प्रतिषेधौ उक्त्वा तूष्णीम् आस्ते। अतः क्रिया प्रबन्ध विषये सामीप्य विषये अनद्यतनवत् कार्यं न भवति। अनेन द्वौ प्रतिषेधौ उक्त्वा तूष्णीम् आस्ते तत्र मौनं भवति कस्मिन् विषये तत्र भवति। तेन आयातं यथा प्राप्तमेव अद्यतने भविष्यति। यथा प्राप्तम् अद्यतने भविष्यति एवं यथा प्राप्तं तत्र अद्यतने अर्थात भूताद्यतने भविष्यत्यद्यतने कार्यं भविष्यति अनेन तत्र सिद्ध्यति। इत्थम् अत्र विचारः अत्र सञ्जातः। एतस्मिन् विषये कैयटग्रन्थः अवलोकनीयः वर्तते।
अतीव शोभनतया कैयटः भाष्यास्यं प्रकटितवान्। विचारयामः वयम्। अत्र यत् भाष्ये वर्तते लुङ् लिटोश्च यथा अयथाकालं प्रयोगः प्रसज्जेत् इति विषये पूर्वं तत्र किमपि आशंक्यते। ननु वत्करणात् सादृश्यात् संकरः न भविष्यति। यतो यद्वत्करणं वर्तते तद् न भवति, तद्वद् भवति इत्यर्थः। नद्यतनवत् अथवा अनद्यतनवत् क्रियापुरुषसमीपयोः कार्यं न भवति। एवं रूपेण वत्करणात् सादृश्यात् तत्र संकरः न भविष्यति इति कस्यचित् प्रश्नः। तस्मिन् विषये कैयटः समाददाति नैतदस्ति। अप्राप्त प्रापणार्थत्वात् अतिदेशस्य। अतिदेशः किं करोति? यत्र प्राप्तं नास्ति तत् कार्यं प्रापयति। अर्थात् अतिदेशः अप्राप्त प्रापणार्थकः भवति। यथा तत्र यः धर्मः तत् यत्र नास्ति किन्तु कार्यं करणीयं वर्तते। यथा राम इत्यत्र य इत्यत्र सुप्तं नास्ति तो सुप्त धर्मस्य अतिदेशः भवति यकारे। तेन यादौ मत्वा सुविच इति सूत्रेण दीर्घः भवति राम इति रूपं सिद्ध्यति। अत्र सुप्तस्य अप्राप्तस्य प्रापणम् अतिदेशं विदधाति। तेन यकारोऽपि सुप् भवति स्थानिवत्वात्। एवमेव एतस्य विषयः आयाति। अप्राप्त प्रापणार्थत्वात् अतिदेशस्य भूत भविष्यत् छन्दोपादानेन भूत भविष्यत् शब्दोपादानेन। तो भूत शब्दस्य भविष्यत् शब्दस्य च यः प्रयोगः वर्तते, उपादानं ग्रहणं वर्तते, तत्र लुङ् लिटोर् विधानेऽपि तत्र यद्यपि सामान्य भूततया लुङ् लकारस्य प्रयोगः, सामान्य भविष्यत्तया लिट् लकारस्य प्रयोगः भवति। अद्यतने दृष्टत्वमात्रेण तत् एतत् कार्यम् अद्यतने दृष्टं वर्तते। अयथाकाल में प्रसंग उच्यते। अयथाकाल अर्थात तत्र अनद्यतन भूते अद्यतन तत्र अद्यतन भूते अनद्यतन भूते एवमेव अद्यतन भविष्यति अनद्यतन भविष्यति उभयत्र तत्र प्राप्तिरस्ति। वत्करणं तु तदा विस्पष्टार्थमेव स्यात्। तस्मिन् विषये वत्करणं तत्र विस्पष्टार्थं वर्तते। प्रतिषेधोपादाने तु वत्करणम् अनद्यतन विहित विशेष विहितानामपि प्रतिषेधार्थं भवति। तत्र वत्करणे सति किं स्यात्? वत्करणं तु विस्पष्टार्थं माने विषय तत्र विशिष्ट रूपेण स्पष्ट प्रतिपत्तये भवति। किन्तु यदा प्रतिषेधस्य ग्रहणं क्रियते न इति भवति। एवं रूपेण प्रतिषेधः यदा भवति तदा वत्करणम् अनद्यतन विशेष विहितानामपि प्रतिषेधार्थम अर्थात तत्र अनद्यतन विशेष विहितौ यौ द्वौ लकारौ अत्र वर्तन्ते। यथा भूतानद्यतन विषये तत्र लङ् लकारस्य प्रयोगः भवति। भविष्यदनद्यतन विषये तत्र लुट् लकारस्य प्रयोगः तस्य प्रतिषेधः भवति। अन्यथा वत्करणम् अनर्थकं स्यात् नाद्यतन इत्येव तत्र ब्रूयात्। एवं रूपेण समाहितम्। तेन परोक्षे लिट् हर्षशतोर्लङ् च लट्स्मे पुरिलुङि चास्मे इत्येतत् सूत्रविहिता अभिप्रत्ययाः प्रतिषिध्यन्ते अनेन सिद्धम्। एवं रूपेण एतस्य सूत्रस्य सम्यक्तया व्याख्यानम् अत्र विहितं वर्तते। नागेशभट्टस्य अत्र कश्चन नूतनः विचारः नास्ति कृत्वा नागेशग्रन्थः अस्माभिः न स्पृश्यते। अत्र विनम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।